ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र दिवादिप्रकरणं तिङन्तभागे दिवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र आदौ तावत् लीङ् श्लेषणे इति धातुमादाय अस्माभिः विमर्शः कृतः। तत्र विशिष्य सूत्रम् अस्माभिः पठितं विभाषा लीयते इति। नाम विगतपाठे इदं सूत्रमारब्धमासीत्। तस्य सूत्रस्य अर्थः गतपाठे दृष्टः। लीयतेः इति यकानिर्देशः न तु शना इति सिद्धान्तः गतपाठे पठितः। विगतपाठे पठितः। सूत्रार्थः गतपाठे पठितः यत् लीङोः आत्वं वा स्यात् एज् विषये ल्यपि च इति। ततः लेता लाता लेष्यते लास्यते इति इमानि उदाहरणानि दृष्टानि। प्रत्युदाहरणं तु तत्र दृष्टं लीयते लिल्ये इति च। ततः व्रीं वृणोत्यर्थे इति धातुः पठितः। व्रीयते विव्रिये इत्यादीनि रूपाणि अस्य साधितानि। गणसूत्रं स्वादय ओदितः इति पठितं। तस्य फलं तु निष्ठानत्वं भवति इति दृष्टं। ततः पीं पाने मां माने ईं गतौ प्रीं गतौ इति एते धातवः पठिताः। ततः अग्रे चत्वारः परस्मैपदिनः इतोपि भवन्ति धातवः इत्युक्तम्। अतः शोतनूकरणे इति धातुः पठितः। ततः सूत्रम् ओतः शनि इति अस्माभिः अग्रिमं पठितं शोधातुविषये। सूत्रस्य अर्थः दृष्टः। लोपः स्यात् छनि। शतिश्यतः शन्ति, शशौ शशतुः शाता शास्यति इत्यादीनि रूपाणि दृष्टानि। लुङि तु विभाषाघ्राधे क्षाच्छासः इति सिचः वा लुक् इति दृष्टं। ततः यस्मिन् पक्षे लुक् न भवति तत्र तु यमनमनमातां सक्च इत्यनेन तत्र इट्सकौ भवतः। अतः तत्र द्विविधानि रूपाणि लभ्यन्ते। अशात् अशातात् अशाताम् अशुः इति सिज्लोपपक्षे, तदभावे यक्सिटोः पक्षे अशासीत् अशासिष्टाम् इत्यादीनि रूपाणि भवन्ति। ततः छो छेदने, शो अन्तकर्मणि, दो अवखण्डने इति एते धातवः पठिताः। पुनः तत्र आत्मनेपदिनः 15 धातवः पठितुमारब्धाः। तत्र प्रथमः धातुः जनीप्रादुर्भावे इति पठितः। तत्सम्बद्धः विशेषः ज्ञाजनोर्जा इति एकेन सूत्रेण। अनयोर्जादेशः स्याच्छिति इति अपरः च विशेषः जनिवध्योश्च इत्यनेन सूत्रेण पठितः। तत्र जायते, जज्ञे, जज्ञाते, जज्ञिरे, जनिता, जनिष्यते इत्यादीनि रूपाणि पुरस्कृत्य अन्यान्यपि रूपाणि प्रतिलकारम् अस्माभिः उक्तानि। ततश्च जनिवध्योश्च इति अग्रिमं नाम अस्य सूत्रस्य अर्थः दृष्टः। अनयोः उपधायाः वृद्धिर्न स्यात्। चिणि ङिणिति कृति च अजनि अजनिष्ट इति लुङि कश्चन विशेषः तत्र दृष्टः। ततः तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः लक्षिताः। दीपेति
वाचिणिति च्लेः इति शेषः अजन्यित इति स्थिते उपधावृद्धौ प्राप्तायां जनिवध्योश्च अतोपधायाः इत्यतः उपधायाः इति मृजेर्वृद्धिः इत्यतः वृद्धिरिति नोदात्तोपदेशस्य इत्यतः नेति आतो युक्तिणकृतोः इत्यतः चिणकृतोः इति अचौण्यणिति इत्यतः इत्यतोऽण्यणिति चानुवर्तते तदाह अनयोरिति इति एतावत्पर्यन्तः च व्याख्यायाः भागः अस्माभिः दृष्टः। किञ्च तत्र अयम् अस्माकं क्रमे तृतीयः पाठः दिवादिप्रकरणस्य सम्पन्नः अभूत्। अधुना तावत् अग्रिमः पाठः दिवादिप्रकरणस्य तत्र चतुर्थः पाठः अस्माकं क्रमे आरब्धः भवति। दिवादिप्रकरणस्य अस्य चतुर्थस्य पाठस्य आरम्भे अस्माभिः अग्रिमः धातुः पठनीयः वर्तते। दीपी इति मूलं पश्यामश्चेत् दीपी दीप्तौ 50 धातुः एषः भवति। तत्र व्याख्याता कथयति दीपी धातुः ईदित्, अयं धातुः ईदित् वर्तते। समीचीनं। ततः कथयति दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् इति च्लेः चिणविकल्पं मत्वा आह। साक्षात् व्याख्याता लुङः एव चर्चां कुर्वन्नस्ति, परन्तु वयं तु क्रमशः अस्य धातोः अन्यानि रूपाणि यानि सम्भवन्ति तेषां रूपाणां विषये अपि कथयामः। तत्र लट् लकारे दीप्यते, दीप्येते, दीप्यन्ते इति, यतोहि 15 धातून् वयम् आत्मनेपदिनः पठन्तः स्मः इति तत्र अवधानं कर्तव्यम्। आत्मनेपदित्वं च कथं भवति इति अपि वयं जानीमः। तत्तन्निमित्तं पुरस्कृत्य निर्णीमः यत् अत्र कथम् आत्मनेपदत्वं भवति इति। अस्तु तर्हि लटि दीप्यते, दीप्येते, दीप्यन्ते, दीप्यसे, दीप्येथे, दीप्यध्वे, दीप्ये, दीप्यावहे, दीप्यामहे इति लटः एकं रूपं मूले प्रदत्तमस्ति। लिटः रूपं पश्यामश्चेत् तत्र दीपे द्वित्वम् अभ्यासह्रस्वादिकं च विधाय दिदीपे, दिदीपाते, दिदीपिरे, दिदीपिषे, दिदीपाथे, दिदीपिध्वे, दिदीपे, दिदीपिवहे, दिदीपिमहे इति इमानि च तत्र क्रियापदानि लिट् लकारे भवन्ति। लुटि तावत् दीपिता इति। दीपिता, दीपितारौ, दीपितारः, दीपिता, दीपितासे, दीपितासाथे, दीपिताद्भे, दीपिताहे, दीपितास्वहे, दीपितास्महे। ततः लुटि दीपिष्यते, दीपिष्येते, दीपिष्यन्ते, लृटि लृटि दीपिष्यते, दीपिष्येते, दीपिष्यन्ते, दीपिष्यसे, दीपिष्येथे, दीपिष्यध्वे, दीपिष्ये, दीपिष्यावहे, दीपिष्यामहे। ततः लोटि दीप्यतां, दीप्येतां, दीप्यन्तां, दीप्यस्व, दीप्येधां, दीप्यध्वं, दीप्यै, दीप्यावहै, दीप्यामहै। ततः लङि अदीप्यता, अदीप्येताम्, अदीप्यन्ता, अदीप्यथाः, अदीप्येथाम्, अदीप्यध्वम्, अदीप्ये, अदीप्यावहि, अदीप्यामहि। ततः अग्रे विधिलिङ्गलकारः भवति दीप्येता, दीप्येयातां, दीप्येरन्, दीप्येथाः, दीप्येयाथां, दीप्येध्वं, दीप्येया, दीप्येवहि, दीप्येमहि। आशीर्लिङ्गलकारे दीपिशीष्ट, दीपिशीष्ट, दीपिशीयास्तां, दीपिशीरन्, दीपिशीष्ठाः, दीपिशीयास्थां, दीपिशीध्वं, दीपिशीय, दीपिशीवहि, दीपिशीमहि इति इमानि रूपाणि भवन्ति। ततः लुङ् लकारे तत्र व्याख्यात्रा
अपि उच्यमानम् अस्ति। मूले अदीपि अदीपिष्ट, तत्र व्याख्यात्रा उक्तं दीपजन इति च्लेः चिणविकल्पं मत्वा आह अदीपि अदीपि अदीपिष्ट इति, नाम रूपद्वयं भवति प्रथमपुरुषस्य एकवचने। अतः अदीपि अदीपिष्ट, ततः अदीपिषाताम् अदीपिषत, अदीपिष्ठाः अदीपिषाथाम् अदीपिध्वम् अदीपिध्वम् अदीपिषि अदीपिष्वहि अदीपिष्महि। ततः लृङ्लकारे अदीपिष्यत अदीपिष्येताम् अदीपिष्यन्त अदीपिष्यथाः अदीपिष्येथाम् अदीपिष्यध्वम् अदीपिष्ये अदीपिष्यावहि अदीपिष्यामहि इति इमानि रूपाणि तत्र भवन्ति। ततः अग्रे धातुः भवति पूरी इति। पूरी धातुरपि ईदित् इति। तत्र पूरी आप्यायने इत्युक्तमस्ति खलु। किं नाम आप्यायनम्? अर्थात् तदेव पूर्णतां प्रति नयनत्वम् अथवा पूर्णत्वं, तादृशे अर्थे अयं धातुः भवति। ईदित् वर्तते। कथयति दीपजनः इति चिण। अस्तु, अयमपि व्याख्याता लुङि एव विशेषं कथयन्नस्ति। अन्यानि रूपाणि वयं कथयामः। मूले लटः एकं रूपं दत्तम् अस्ति, पूर्यते इति। अतः लटि सर्वाणि रूपाणि वदामः। पूर्यते, पूर्येते, पूर्यन्ते, पूर्यसे, पूर्येथे, पूर्यध्वे, पूर्ये, पूर्यावहे, पूर्यामहे। ततः लिटि अत्र पुपूरे, तत्र द्वित्वादिकम् अभ्यासकार्यादिकं च कृत्वा तत्र पुपूरे, पुपूराते, पुपूरिरे, पुपूरिषे, पुपूराथे, पुपूरिढ्वे, पुपूरे, पुपूरिवहे, पुपूरिमहे इति लिट्लकारे रूपाणि भवन्ति। ततः तत्र लुटि पूरिता, पूरितारो, पूरितारः, पूरितासे, पूरितासाथे, पूरिताध्वे, पूरिताहे, पूरितास्वहे, पूरितास्महे। अयं सकर्मकः भवति धातुः। ततश्च लृट्लकारे पूरिष्यते, पूरिष्येते, पूरिष्यन्ते, पूरिष्यसे, पूरिष्येथे, पूरिष्यध्वे, पूरिष्ये, पूरिष्यावहे, पूरिष्यामहे। लोटि पूर्यतां, पूर्येतां, पूर्यन्तां, पूर्यस्व, पूर्येथां, पूर्यध्वं, पूर्यै, पूर्यावहै, पूर्यामहै। लङि अपूर्यत, अपूर्येताम्, अपूर्यन्त, अपूर्यथाः, अपूर्येथाम्, अपूर्यध्वम्, अपूर्ये, अपूर्यावहि, अपूर्यामहि। विधिलिङि पूर्येत, पूर्येयातां, पूर्येरन्, पूर्येथाः, पूर्येयाथां, पूर्येध्वं, पूर्येय, पूर्येवहि, पूर्येमहि। आशीर्लिङि पूरिशिष्ट, पूरिशियास्तां, पूरिशिरन्, पूरिशिष्ठाः, पूरिशियास्थां, पूरिशिष्ठं, पूरिशीय, पूरिशीवहि, पूरिशीमहि। लुङि अपूरिष्ट, अपूरिषाताम्, अपूरिषत, अपूरिष्ठाः, अपूरिषाथाम्, अपूरिध्वम्, अपूरिषि, अपूरिष्वहि, अपूरिष्महि। लृङ्लकारे लुङि विशेषः उक्तः खलु। तत्र रूपद्वयम् अपूरि, अपूरिष्ट। कुतः कथयति दीपजनबुधपूरि, तत्र पूरि धातुः अपि पठितः इति चिणविकल्पं मत्वा आह अपूरि, अपूरिष्ट इति। सम्यक्। ततः अग्रे धातुः वर्तते तूरी, हिंसा गत्योः। व्याख्याता कथयति तूरी इत्यादयोऽपि चूरी, दाहे इत्यन्ताः ईदितः एव। सम्यक्। अस्तु। तूरी इति अग्रिमः धातुः भवति। तूर्यते, तुतूरे इति रूपद्वयं मूले दत्तं दृश्यते। अन्यानि रूपाणि वयं वदामः। तूर्यते, तूर्येते, तूर्यन्ते, तूर्यसे, तूर्येथे, तूर्यध्वे, तूर्ये, तूर्यावहे, तूर्यामहे। लिटि तुतूरे, तुतूराते, तुतूरिरे,
तुतूरिषे तुतूराथे तुतूरिठ्वे तुतूरे तुतूरिवहे तुतूरिमहे लुटि तूरिता तूरितारौ तूरितारः तूरितासे तूरितासाथे तूरिताध्वे तूरिताहे तूरितास्वहे तूरितास्महे लृटि तूरिष्यते तूरिष्येते तूरिष्यन्ते तूरिष्यसे तूरिष्येथे तूरिष्यध्वे तूरिष्ये तूरिष्यावहे तूरिष्यामहे लोटि तूर्यतां तूर्येतां तूर्यन्तां तूर्यस्व तूर्येथां तूर्यध्वं तूर्यै तूर्यावहै तूर्यामहै लङि अतूर्यता अतूर्येताम् अतूर्यन्ता अतूर्यथाः अतूर्येथाम् अतूर्यध्वम् अतूर्ये अतूर्यावहि अतूर्यामहि विधिलिङि तूर्येता तूर्येयातां तूर्येरन् तूर्येथाः तूर्येयाथां तूर्येध्वम् तूर्येय तूर्येवहि तूर्येमहि आशीर्लिङि तूरिशिष्ट तूरिशीयास्तां तूरिशीरन् तूरिशिष्ठाः तूरिशीयास्थां तूरिशीध्वं तूरिशीय तूरिशीवहि तूरिशीमहि लुङि अतूरिष्ट अतूरिषाताम् अतूरिषता अतूरिष्ठाः अतूरिषाथाम् अतूरिध्वम् अतूरिषि अतूरिष्वहि अतूरिष्महि लृङि अतूरिष्यता अतूरिष्येताम् अतूरिष्यन्त अतूरिष्यथाः अतूरिष्येथाम् अतूरिष्यध्वम् अतूरिष्ये अतूरिष्यावहि अतूरिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। समीचीनं। ततः अग्रे अग्रिमः धातुः अस्माभिः पठनीयः वर्तते। मूले तत्र धूरि इति धातुः पठितः अस्ति। धूरि गूरि हिंसागत्योः एतद् धातुद्वयं हिंसार्थे गत्यर्थे च भवति। अतः धूरि इत्यस्य रूपाणि आदौ कथयामः। धूर्यते धूर्येते धूर्यन्ते धूर्यसे धूर्येथे धूर्यध्वे धूर्ये धूर्यावहे धूर्यामहे लिटि दुधूरे दुधूराते दुधूरिरे दुधूरिषे दुधूराथे दुधूरिठ्वे दुधूरे दुधूरिवहे दुधूरिमहे लुटि धूरिता धूरितारौ धूरितारः धूरितासे धूरितासाथे धूरिताध्वे धूरिताहे धूरितास्वहे धूरितास्महे लृटि धूरिष्यते धूरिष्येते धूरिष्यन्ते धूरिष्यसे धूरिष्येथे धूरिष्यध्वे धूरिष्ये धूरिष्यावहे धूरिष्यामहे लोटि धूर्यतां धूर्येतां धूर्यन्तां धूर्यस्व धूर्येथां धूर्यध्वं धूर्यै धूर्यावहै धूर्यामहै लङि अधूर्यता अधूर्येताम् अधूर्यन्ता अधूर्यथाः अधूर्येथाम् अधूर्यध्वम् अधूर्ये अधूर्यावहि अधूर्यामहि विधिलिङि धूर्येता धूर्येयातां धूर्येरन् धूर्येथाः धूर्येयाथां धूर्येध्वं धूर्येय धूर्येमहि धूर्येवहि धूर्येमहि आशीर्लिङि धूरिशीष्ट धूरिशीयास्तां धूरिशीरन् धूरिशीष्ठाः धूरिशीयास्थां धूरिशीध्वं धूरिशीय धूरिशीवहि धूरिशीमहि ततः लुङि अधूरिष्ट अधूरिषाताम् अधूरिषत अधूरिष्ठाः अधूरिषाथाम् अधूरिध्वम् अधूरिषि अधूरिष्वहि अधूरिष्महि लृङि अधूरिष्यता अधूरिष्येताम् अधूरिष्यन्त अधूरिष्यथाः अधूरिष्येथाम् अधूरिष्यध्वम् अधूरिष्ये अधूरिष्यावहि अधूरिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे गूरी इत्यपि धातुः भवति। अतः गूर्यते गूर्येते गूर्यन्ते गूर्यसे गूर्येथे गूर्यध्वे गूर्ये गूर्यावहे गूर्यामहे ततः लिटि जुगूरे जुगूराते जुगूरिरे जुगुरिषे जुगूराथे जुगूरिध्वे जुगुरे जुगुरिवहे जुगुरीमहे जुगुरिमहे ततः लुटि
गूरिता गूरितारौ गूरितारः, गूरिता से गूरिता साथे गूरिता द्वे, गूरिता है गूरिता स्वहे गूरिता स्महे लृटि, गूरिष्यते गूरिष्येते गूरिष्यन्ते, गूरिष्यसे गूरिष्येथे गूरिष्यध्वे, गूरिष्ये गूरिष्यावहे गूरिष्यामहे लोटि, गूर्यतां गूर्येतां गूर्यन्तां, गूर्यस्व गूर्येथां गूर्यध्वं, गूर्यै गूर्यावहै गूर्यामहै लङि, अगूर्यता अगूर्येताम् अगूर्यन्ता, अगूर्यथाः अगूर्येथाम् अगूर्यध्वम्, अगूर्ये अगूर्यावहे अगूर्यावहि अगूर्यामहि। ततः लङः अनन्तरं विधिलिङ्गलकारः गूर्येता गूर्येयातां गूर्येरन्, गूर्येथाः गूर्येयाथां गूर्येध्वं, गूर्यै गूर्येय गूर्येवहि गूर्येमहि। आशीलिङ्गलकारे गूरिशिष्ट गूरिशीयास्तां गूरिशीरन्, गूरिशिष्ठाः गूरिशीयास्थां गूरिशीध्वं, गूरिशीय गूरिशीवहि गूरिशीमहि। तदनन्तरम् अग्रे लकारः भवति लुङ्लकारः अगूरिष्ठा अगूरिषाताम् अगूरिषता, अगूरिष्ठाः अगूरिषाथाम् अगूरिष्ठम्, अगूरिषि अगूरिष्वहि अगूरिष्महि लृङि, अगूरिष्यता अगूरिष्येताम् अगूरिष्यन्ता, अगूरिष्यथाः अगूरिष्येथाम् अगूरिष्यध्वम्, अगूरिष्ये अगूरिष्यावहि अगूरिष्यामहि। सम्यक्। तदनन्तरम् अग्रिमः धातुः अस्ति मूले आम् किं कथयति मूले धूर्यते दुधूरे गूर्यते जुगूरे। आम् नाम अनयोः धातोः एकमेकं रूपं मूले उक्तवान्। अग्रे अस्ति धूरि जूरि, नैव घूरि जूरि, हिंसा वयोहान्योः, हिंसार्थे अपि भवतः वयोहान्यार्थे अपि भवतः एतौ धातु। समीचीनं। मूलरूपाणि न दत्तानि, अस्माभिः वक्तव्यानि। घूरि इत्यस्य आदौ वदामः। तत्र घूर्यते घूर्येते घूर्यन्ते, घूर्यसे घूर्येथे घूर्यध्वे, घूर्ये घूर्यावहे घूर्यामहे इति रूपाणि भवन्ति। ततः तत्र अग्रे लिट् लकारः भवति। जुघूरे जुघूराते जुघूरिरे, जुघूरिषे जुघूराथे जुघूरिध्वे, जुघूरे जुघूरिवहे जुघूरिमहे लोटि लुटि, नैव अग्रे सत्यं लुट् भवति। घूरिता घूरितारौ घूरितारः, घूरितासे घूरितासाथे घूरिताध्वे, घूरिताहे घूरितास्वहे घूरितास्महे। सम्यक्। ततः लृट् लकारः घूरिष्यते घूरिष्येते घूरिष्यन्ते, घूरिष्यसे घूरिष्येथे घूरिष्यध्वे, घूरिष्ये घूरिष्यावहे घूरिष्यामहे लोटि, घूर्यतां घूर्येतां घूर्यन्तां, घूर्यस्व घूर्येधां घूर्यध्वं, घूर्यै घूर्यावहै घूर्यामहै लङि, अघूर्यता अघूर्येताम् अघूर्येथाम् अघूर्यध्वम्, अघूर्ये अघूर्यावहि अघूर्यामहि। विधिलिङि घूर्येता घूर्येयातां घूर्येरन्, घूर्येथाः घूर्येयाथां घूर्येध्वं, घूर्येय घूर्येवहि घूर्येमहि। आशीर्लिङि घूरिशिष्ट घूरिशीयास्तां घूरिशीरन्, घूरिशिष्ठाः घूरिशीयास्तां घूरिशीध्वं, घूरिशीय घूरिशीवहि घूरिशीमहि लुङि, अघूरिष्ट अघूरिषाताम् अघूरिषता, अघूरिष्ठाः अघूरिषाथाम् अघूरिष्ठम्, अघूरिषि अघूरिष्वहि अघूरिष्महि लृङि, अघूरिष्यत अघूरिष्येताम् अघूरिष्यन्त, अघूरिष्यथाः अघूरिष्येथाम् अघूरिष्यध्वम्, अघूरिष्ये अघूरिष्यावहि अघूरिष्यामहि इति इमानि रूपाणि भवन्ति।
अग्रे जूरी इति अस्ति। अस्मिन्नेव अर्थे अनयोः हिंसावयोहान्योः अर्थयोः। ततः लटि जूर्यते जूर्येते जूर्यन्ते जूर्यसे जूर्येथे जूर्यध्वे जूर्ये जूर्यावहे जूर्यामहे लिटि जुजूरे जुजूराते जुजूरिरे जुजूरिषे जुजूराथे जुजूरिध्वे जुजूरे जुजूरिवहे जुजूरिमहे लुटि जूरिता जूरितारो जूरितारः जूरितासे जूरितासाथे जूरिताध्वे जूरिताहे जूरितास्वहे जूरितास्महे लृटि जूरिष्यते जूरिष्येते जूरिष्यन्ते जूरिष्यसे जूरिष्येथे जूरिष्यध्वे जूरिष्ये जूरिष्यावहे जूरिष्यामहे लोटि जूर्यतां जूर्येतां जूर्यन्तां जूर्यस्व जूर्येथां जूर्यध्वं जूर्यै जूर्यावहै जूर्यामहै लङि अजूर्यता अजूर्येताम् अजूर्यन्ता अजूर्यथाः अजूर्येथाम् अजूर्यध्वम् अजूर्ये अजूर्यावहि अजूर्यामहि विधिनिङि जूर्येता जूर्येयातां जूर्येरन् जूर्येथाः जूर्येयाथां जूर्येध्वं जूर्येय जूर्येवहि जूर्येमहि आशीर्लिङि जूरिशिष्ट जूरिषीयास्तां जूरिषीरन् जूरिशिष्ठाः जूरिषीयास्थां जूरिषीठ्वं जूरिषीय जूरिषीवहि जूरिषीमहि सम्यक्। ततः लुङ्लकारः अजूरिष्ट अजूरिषाताम् अजूरिषत अजूरिष्ठाः अजूरिषाथाम् अजूरिठ्वम् अजूरिषि अजूरिष्वहि अजूरिष्महि लृङि अजूरिष्यत अजूरिष्येताम् अजूरिष्यन्त अजूरिष्यथाः अजूरिष्येथाम् अजूरिष्यध्वम् अजूरिष्ये अजूरिष्यावहि अजूरिष्यामहि। ततः अग्रे धातुः द्रष्टव्यः शूरी हिंसा स्तम्भनयोः इत्यस्ति। तत्र स्तम्भनम् इति अपि कश्चन क्रियाविशेषः अवरोधविशेषः बहुषु अर्थेषु प्रयुज्यते। ष्टभिः तत्र धातुः भवति। अतः अनयोः द्वयोः अर्थयोः अयं धातुः पठ्यते। तत्र मारणं मोहनम् उच्चाटनं स्तम्भनम् इत्यादयः भवन्ति कर्तेषु इदमपि एकं स्तम्भनमपि एकम् अस्तु। तान्त्रिकाणां वदामि, तन्त्रविद्यावेत्तारः एतत् सर्वं कुर्वन्ति भवतु। अन्येपि अर्थाः भवितुमर्हन्ति। शूरी तत्र शूर्यते शूर्येते शूर्यन्ते शूर्यसे शूर्येथे शूर्यध्वे शूर्ये शूर्यावहे शूर्यामहे। अग्रे लिट् लकारः भवति। शुशूरे शुशूराते शुशूरिरे शुशूरिषे शुशूराथे शुशूरिध्वे शुशूरे शुशूरिवहे शुशूरिमहे। लुट् लकारः अग्रे भवति। शूरिता शूरितारो शूरितारः शूरितासे शूरितासाथे शूरिताध्वे शूरिताहे शूरितास्वहे शूरितास्महे। लृटि शूरिष्यते शूरिष्येते शूरिष्यन्ते शूरिष्यसे शूरिष्येथे शूरिष्यध्वे शूरिष्ये शूरिष्यावहे शूरिष्यामहे। लोटि शूर्यतां शूर्येतां शूर्यन्तां शूर्यस्व शूर्येथां शूर्यध्वं शूर्यै शूर्यावहै शूर्यामहै। सम्यक्। लङि अशूर्यत अशूर्येताम् अशूर्यन्त अशूर्यथाः अशूर्येथाम् अशूर्यध्वम् अशूर्ये अशूर्यावहि अशूर्यामहि। सम्यक्। विधिलिङि शूर्येत शूर्येयातां शूर्येरन् शूर्येथाः शूर्येयाथां शूर्येध्वं शूर्येय शूर्येवहि शूर्येमहि। आशीर्लिङि शूरिशिष्ट शूरिशीयास्तां शूरिशीरन् शूरिशिष्ठाः शूरिशीयास्थां शूरिशीध्वं शूरिशीय शूरिशीवहि शूरिशीमहि। लुङ्लकारे अशूरिष्ट अशूरिषाताम् अशूरिषत अशूरिष्ठाः अशूरिषाथाम् अशूरिध्वम्
अशूर्षि अशूर्ष्वहि अशूर्ष्महि। सम्यक्। ततः लृङि अशूरिष्यत अशूरिष्येताम् अशूरिष्यन्त अशूरिष्यथाः अशूरिष्येथाम् अशूरिष्यध्वम् अशूरिष्ये अशूरिष्यावहि अशूरिष्यामहि इति इमानि रूपाणि भवन्ति। समीचीनं। ततः अग्रे धातुः भवति चूरीदाहे। सम्यक्। सकर्मकः। तस्य रूपाणि चूर्यते चूर्येते चूर्यन्ते, चूर्यसे चूर्येथे चूर्यध्वे, चूर्ये चूर्यावहे चूर्यामहे। लिटि चुचूरे चुचूराते चुचूरिरे, चुचूरिषे चुचूराथे चुचूरिढ्वे, चुचूरे चुचूरिवहे चुचूरिमहे। एवं खलु। ततः लुटि चूरिता चूरितारौ चूरितारः, चूरितासे चूरितासाथे चूरिताध्वे, चूरिताहे चूरितास्वहे चूरितास्महे। लृटि चूरिष्यते चूरिष्येते चूरिष्यन्ते, चूरिष्यसे चूरिष्येथे चूरिष्यध्वे, चूरिष्ये चूरिष्यावहे चूरिष्यामहे। लोटि चूर्यतां चूर्येतां चूर्यन्तां, चूर्यस्व चूर्येतां चूर्यध्वम्, चूर्यै चूर्यावहै चूर्यामहै। लङि अचूर्यता अचूर्येताम् अचूर्यन्त, अचूर्यथाः अचूर्येथाम् अचूर्यध्वम्, अचूर्ये अचूर्यावहि अचूर्यामहि। विधिलिङि चूर्येता चूर्येयातां चूर्येरन्, चूर्येथाः चूर्येयाथां चूर्येध्वम्, चूर्येय चूर्येवहि चूर्येमहि। आशीर्लिङि चूरिशीष्ठ चूरिशीयास्तां चूरिशीरन्, चूरिशीष्ठाः चूरिशीयास्थां चूरिशीध्वम्, चूरिशीय चूरिशीवहि चूरिशीमहि। लृङि लुङ् लकारे अचूरिष्टा अचूरिषाताम् अचूरिषत, अचूरिष्ठाः अचूरिषाथाम् अचूरिध्वम्, अचूरिषि अचूरिष्वहि अचूरिष्महि। ततः लृङ् लकारे अचूरिष्यत अचूरिष्येताम् अचूरिष्यन्त, अचूरिष्यथाः अचूरिष्येथाम् अचूरिष्यध्वम्, अचूरिष्ये अचूरिष्यावहि अचूरिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। ततः अग्रे व्याख्याता अपि इङ्गितं करोति। तप ऐश्वर्ये वा इति। तप ऐश्वर्ये वा कथयति ष्यन् आत्मनेपदं चेति भावः। एवं खलु। अत्र कश्चन विशेषः उच्यमानः अस्ति। किं कथयति ष्यन् आत्मनेपदं चेति शेषः। तर्हि वा इत्यनेन किं गृह्यते? तप ऐश्वर्ये वा इति कथयन्नस्ति। कथयति अयं धातुः ऐश्वर्ये वा तं श्यनौ लभते। एवमेव आत्मनेपदं चेति शेषः मूले उक्तमेव खलु। व्याख्यातारं पश्यामः। कथयति उभयोः प्रकृतत्वात् इत्यादि अभिप्रेत्य शेषं पूरयति। नाम इदं धातुपाठवचनं किम् ऐश्वर्ये वा शेषं पूरयति। किं श्यनन्तङं चेति किमुक्तं मूले अयं धातुः ऐश्वर्ये नाम ऐश्वर्यार्थे वा श्यनन्तङं च लभते। नाम श्यनः अपि अत्र विकल्पः वर्तते, अपि च तङः अपि अत्र विकल्पः वर्तते इति। एवं खलु। अतः तत्र ष्यन् पक्षे अपि रूपं भविष्यति, षण्णभावे अपि भविष्यति, तङ् पक्षे अपि भविष्यति, पुनः तिङ् परस्मैपदपक्षे अपि रूपाणि अत्र भविष्यन्ति। तानि अग्रे कथयिष्यति। सम्यक्। कथयति मूले अन्यदा तु षड्विकरणः परस्मैपदी इत्यर्थः इति। नाम ऐश्वर्यार्थे तु अयं नाम विकल्पेन शनं तङं च लभते। अन्यदा नाम अन्यस्मिन् काले तु नाम ऐश्वर्यात् भिन्नार्थे तु षड्विकरणः परस्मैपदी इत्यर्थः। तदा षड्विकरणः परस्मैपदी च अयं धातुः भवति। कथयति अन्यदात् इति कथयति व्याख्यातारं पश्यन्तु। ऐश्वर्यात्
अन्यत्र अर्थे वृत्तिदशायाम् इत्यर्थः। केचित्विति नाम अन्येषां मतमत्र पुरस्कृत्य कथयति। मूले तत्र उच्यते खलु केचित्विति। आम् केचित्तु वाग्रहणं वृतुधातोः आद्यवयवम् इच्छन्ति इति। तप ऐश्वर्ये स्पष्टं करोति व्याख्याता। तप ऐश्वर्ये वा वृतुवर्णे इति धातुपाठे स्थितम्। इतः अग्रिमं धातुं यदि पश्यामः तत्र ऊनषष्ट्युत्तर 1100तमः धातुः अस्ति खलु तप ऐश्वर्ये। तदनन्तरं पश्यन्तु षष्ट्युत्तर 1100तमः धातुः वृतु। तर्हि किं कथयति केचित्तु वाग्रहणं वृतुधातोः अवयवम् इच्छन्ति। व्याख्याता तत्र कथयति तप ऐश्वर्ये वा वृतुवर्णे इति धातुपाठे स्थितम् इति। तत्र वा वृतुवर्णे इत्येवं वा शब्दं वृतु इत्यस्य आद्यवयवम् इच्छन्ति इत्यर्थः। एवं च तपः ऐश्वर्ये इत्येव स्थितं। नाम वा वृतु अस्ति अग्रिमः धातुः इति केचन इच्छन्ति। कथयति अस्मिन् पक्षे तपधातोः नित्यमेव श्यन् तं चेति भावः। नाम ये इत्थं वृतुधातोः एव अवयवत्वेन वा इति पश्यन्ति एवं खलु इति मतान्तरं वर्तते। मतान्तरं नाम अन्येषां मते इदं भवति इति भावः। तत्पक्षान्तरं वृतु इति धातु पठनवेलायामेव अग्रे तत्र प्रतिपादयिष्यते। नाम तत्र कीदृशानि रूपाणि भवन्ति इति वक्ष्यते। अस्तु कथयति तप्यते इति एवं खलु। तर्हि तत्र रूपाणि वदामः। तप्यते तप्येते तप्यन्ते तप्यसे तप्येते तप्यध्वे तप्ये तप्यावहे तप्यामहे इति इमानि रूपाणि भवन्ति। ततः लिटि ते पाते अत्र एत्वाभ्यासलोपो स्मर्तव्यो सम्यक्। ते नाम वस्तुतः उभयपदी त्वम् सम्पन्नमस्ति अर्थभेदः अस्ति। अतः वयं क्रमशः परस्मैपदेपि आत्मनेपदेपि रूपाणि वदन्तः गच्छामः। परस्मैपदे तपति तपतः तपन्ति तपसि तपतः तपतः तपामि तपावः तपामः सम्यक् आत्मनेपदे उक्तानि एव। लिटि तत्र लिट् लकारे अपि भेदः भवेत् वा नाम द्विविधानि रूपाणि स्युः वा। तत्र किमुक्तं सिद्धान्तः कः अस्ति अयं धातुः ऐश्वर्ये वा श्यनन्तङञ्च लभते इति अस्ति। ऐश्वर्ये विकल्पेन श्यनन्तङञ्च लभते। श्यनः अपि विकल्पः अस्ति तङः अपि विकल्पः अस्ति। उभयतः अपि रूपाणि न भवेयुः वा अथवा श्यनः पक्षे एव विकल्पः वा तथा तु न स्यात् वा न वा। अस्तु अग्रे लिटः रूपाणि वदामः। तेपे ते पाते तेपिरे तेपिषे ते पाथे तेपि द्वे तेपे तेपि वहे तेपि महे। अत्र परस्मैपदे रूपाणि तदेव तताप तेपतुः तेपुः तेपिथ तेपथुः तेप तताप ततपतेतिव ते तेति तेतिव ते तेपिव तेपिम इति इमानि रूपाणि। लुट्लकारे तप्ता तप्तारौ तप्तारः तप्तासे तप्तासाथे तप्ताद्वे तप्ताहे तप्तास्वहे तप्तास्महे। परस्मैपदपक्षे तप्ता तप्तारौ तप्तारः तप्तासे तप्तासाथे तप्ताद्वे नैव तप्तासि तप्तास्थः तप्तास्थ तप्तास्मि तप्तास्वः तप्तास्मः। लृट्लकारे तप्स्यति तप्स्यतः
आत्मनेपदपक्षे तप्स्यते तप्स्येते तप्स्यन्ते तप्स्यसे तप्स्येते तप्स्यध्वे तप्स्ये तप्स्यामहे तप्स्यामहे। ततः परस्मैपदपक्षे तप्स्यति तप्स्यतः तप्स्यन्ते तप्स्यसि तप्स्यथः तप्स्यथः नैव वाश्यनं तङञ्च लभते। एवं तङः अपि विकल्पः खलु, सत्यं, सम्यक्। तप्स्यति तप्स्यतः तप्स्यन्ति तप्स्यसि तप्स्यथः तप्स्यथः तप्स्यामि तप्स्यावः तप्स्यामः। लोटी तपतु तपतात् तपतां तपन्तु तपतपतात् तपतं तपत तपानि तपाप तपाम। आत्मनेपदपक्षे तप्यतां तप्येतां तप्यन्तां तप्यस्व तप्येतां तप्यध्वं तप्यी तप्यावहि तप्यामहे। लङि परस्मैपदपक्षे अतपत् अतपताम् अतपन् अतपः अतपतम् अतपत अतपम् अतपाव अतपाम। लङि आत्मनेपदपक्षे अतप्यत अतप्येताम् अतप्यन्ता अतप्यथाः अतप्येधाम् अतप्यध्वम् अतप्ये तप्यावहि अतप्यामहे। विधिलिङि परस्मैपदपक्षे तपेत् तपेतां तपेयुः तपेः तपेदं तपेत तपेयं तपेव तपेम। आत्मनेपदपक्षे तप्येत तप्येयातां तप्येरं तप्येधाः तप्येयाधां तप्येध्वं तप्येय तप्येवहि तप्येमहि। आशीर्लिङि परस्मैपदपक्षे तप्या तप्यास्तां तप्यासु तप्याः तप्यास्तं तप्यास्तप्यासं तप्यास्व तप्यास्म। आत्मनेपदपक्षे तप्सीष्ट तप्सीयास्तां तप्सीरं तप्सीष्ठाः तप्सीयास्तां तप्सीष्ठं तप्सीय तप्सीवहि तप्सीमहि। लुङ्लकारे परस्मैपदपक्षे तत्र अतप्त अतप्त अत अतपताम् अतपन् अतपः अतपताम् अतपध्वम् अतपि अतपावहि अतपि अतपावहि अतपामहि इति वा। परस्मैपदपक्षे तत्र सिजादीनां का व्यवस्था नैव। अतापीत अतापिष्टम् अतापिषु अतापिः अतापिष्टम् अतापिष्ट अतापिषम् अतापिष्व अतापिष्म। परन्तु अनिट् खलु एषः धातुः, तर्हि तु अतप्त इत्यादीनि एव रूपाणि स्युः। तर्हि तु अतापीत् इत्यादीनि न स्युः। आत्मनेपदपक्षे अतप्त अतप्साताम् अतप्सत अतप्ताः अतप्साताम् अतप्ध्वम् अतप्सि अतप्स्वहि अतप्स्महि। लृङि परस्मैपदपक्षे अतप्स्यत् अतप्स्यताम् अतप्स्यन् अतप्स्यः अतप्स्यतम् अतप्स्यत अतप्स्यम् अतप्स्याव अतप्स्याम। आत्मनेपदपक्षे अतप्स्यत अतप्स्येताम् अतप्स्यन्त अतप्स्यथाः अतप्स्येताम् अतप्स्यध्वम् अतप्स्ये अतप्स्यावहि अतप्स्यामहि। एवं खलु, यतः मूले उक्तं खलु अयं धातुः ऐश्वर्ये वा श्यनं तङञ्च लभते। न, ऐश्वर्ये विकल्पेन श्यन् भवति, तङ् अपि विकल्पेन भवति। एवं खलु, तर्हि शन्युक्तानि रूपाणि शन्रहितानि च रूपाणि आत्मनेपदपक्षे अपि भविष्यन्ति। शन्रूपाणि शन्रहितानि रूपाणि तङ्रहितानि च रूपाणि परस्मैपदे अपि भविष्यन्ति इति अहम् अवगच्छन्नस्मि। यदि मम अस्मिन् बोधे तत्र दोषः तर्हि भवद्भिः परिष्कृत्य ग्राह्यः इति प्रार्थये। व्याख्याता कथयति तप इति ईष्टे इत्यर्थः। नाम इच्छते, नाम ऐश्वर्ये, ऐश्वर्यार्थे, नाम तत्र ईष्टे इत्यत्र ईषधातुः ऐश्वर्यार्थकः स्वीकृतः खलु। ईश ऐश्वर्ये इति भवति खलु। अतः एवं रीत्या अर्थं कथयति पर्यायक्रियापदेन ईष्टे इत्यर्थः। कथयति प्रथमपक्षे ऐश्वर्ये तपतीत्यपि भवति इत्युक्तं। सम्यक्। अतः एव अस्माभिः परस्मैपदपक्षीयाणि अपि रूपाणि अत्र उक्तानि। समीचीनं। ततः अग्रे अस्ति पत इति। तत्र मूले एव उक्तं खलु तप्ता तप्स्यते इति रूपद्वयम् उक्त्वा कथयति मूले पत इति व्यत्यासेन पाठान्तरम्। एवमपि केचन पठन्ति। कथयति तपधातोस्तकारपकारयोः क्रमव्यत्यासेन पत ऐश्वर्ये वा इति पाठान्तरमित्यर्थः। एवं व्यत्यासेन पाठे प्रयोगं दर्शयति। किं द्युत मूले द्युतद्यामानि युतः पत्यमानः
प्रवायुम् अच्छा बृहतीर्विचः एकदेशोऽयं नाम ऋग्मन्त्रस्य अयम् एकदेशः वर्तते। पत्यमान इत्यस्य ईशान इत्यर्थः यदि अत्र लटः शान च आत्मनेपदं शञ्च इति भावः। सम्यक् इति अस्ति कश्चन विशेषः। ततः तत्र अग्रे कथयति पक्षान्तरे इति मूले उक्तं खलु। पक्षान्तरे न ऋतुवर्णे इति आदौ उक्तं, तस्य रूपाणि ऋतु इत्यस्य उकारस्य इतिसंज्ञां विधाय ततः नाम शन् इत्यादिषु आत्मनेपदे वृत्यते इत्यादीनि रूपाणि भविष्यन्ति। पक्षान्तरचर्चां पश्चात् कुर्मः, आदौ एवं विधानि रूपाणि एव वदामः। तत्र वृच्यते इति रूपं भविष्यति लटि प्रथमपुरुषस्य एकवचने। वृत्यते, वृत्येते, वृत्यन्ते, वृत्यसे, वृत्येथे, वृत्यध्वे, वृत्ये, वृत्यावहे, वृत्यामहे। लिटि ववृते, ववृताते, ववृतिरे। ततः मध्यमपुरुषे ववृतिषे, ववृताथे, ववृतिध्वे, ववृते, ववृतिवहे, ववृतिमहे। लुटि वर्तिता, वर्तितारौ, वर्तितारः, वर्तितासे, वर्तितासाथे, वर्तिताध्वे, वर्तिताहे, वर्तितास्वहे, वर्तितास्महे। लृटि वर्तिष्यते, वर्तिष्येते, वर्तिष्यन्ते, वर्तिष्यते, वर्तिष्येथे, वर्तिष्यध्वे, वर्तिष्ये, वर्तिष्यावहे, वर्तिष्यामहे। लोटि वृत्यतां, वृत्येतां, वृत्यन्तां, वृत्यस्व, वृत्येतां, वृत्यध्वं, वृत्यै, वृत्यावहै, वृत्यामहै। लङि अवृत्यता, अवृत्येताम्, अवृत्यन्ता, अवृत्यथाः, अवृत्येताम्, अवृत्यध्वम्, अवृत्ये, अवृत्यावहि, अवृत्यामहि। विधिलिङि वृत्येता, वृत्येयातां, वृत्येरन्, वृत्येथाः, वृत्येयाधां, वृत्येध्वं, वृत्येया, वृत्येवहि, वृत्येमहि। आशीर्लिङि वर्तिशीष्ट, वर्तिशीयास्तां, वर्तिशीरन्, वर्तिशीष्ठाः, वर्तिशीयास्थां, वर्तिशीध्वं, वर्तिशीध्वं, वर्तिशीया, वर्तिशीवहि, वर्तिशीमहि। लुङि अवर्तिष्ठा, अवर्तिषाताम्, अवर्तिषत, अवर्तिष्ठाः, अवर्तिषाथाम्, अवर्तिध्वम्, अवर्तिषि, अवर्तिष्वहि, अवर्तिष्महि। लृङि अवर्तिष्यता, अवर्तिष्येताम्, अवर्तिष्यन्त, अवर्तिष्यथाः, अवर्तिष्येताम्, अवर्तिष्यध्वम्, अवर्तिष्ये, अवर्तिष्यावहि, अवर्तिष्यामहि इति इमानि भवन्ति रूपाणि। पक्षे तदेव वावृतु इत्यपि अस्ति खलु, कथ्यते वावृतु इति पाठपक्षे इत्यर्थः। वावृच्यते वृणोति इत्यर्थः। ऋतुवर्णे इति अस्ति खलु, अतः अपेक्षते इति यावत् वावृतु धातोः प्रयोगं दर्शयति, ततो वावृत्यमानेति मूले पश्यन्तु। ततो वावृत्यमाना सा रामशालां न्यविक्षत इति भट्टिः। अपेक्षमाणा इत्यर्थः। न्यविक्षत् नेर्विषः इति आत्मनेपदं। सम्यक् अग्रे पठिष्यते तत्। नि उपसर्गपूर्वाद् विषधातोः आत्मनेपदं भवति। शल इवुपधादनिटः सः क्व विक्षत, अविक्षत इत्यत्र। समीचीनं भवतु। अन्यानि रूपाणि अत्र वदामः। वावृत्यते, वावृत्येते, वावृत्यन्ते, वावृत्यसे, वावृत्येथे, वावृत्यध्वे, वावृत्ये, वावृत्यावहे, वावृत्यामहे। समीचीनं। लिटि नाम अनेकाचयन् धातुः, अतः आमः अनुप्रयोगः अत्र स्मर्तव्यः। अतः क्रियः क्षन्तव्यः, आम् प्रत्ययः स्मर्तव्यः। तत्र आमन्तात् क्रियः अनुप्रयोगे सति वावृताञ्चक्रे, वावृताञ्चक्राते, वावृताञ्चक्रिरे, वावृताञ्चक्रा
चक्रुषे वावृतान् चक्रुड्भे वा नैव वावृतान् चक्राथे वावृतान् चक्रुड्भे वावृतान् चक्रे वावृतान् चक्रुवहे वावृतान् चक्रुमहे इति क्रियः अनुप्रयोगे। भुवः अनुप्रयोगे तु आत्मनेपदमेव। वावृतां बभूव वावृतां बभूवतुः वावृतां बभूवुः मध्यमपुरुषे वावृतां बभूविथ वावृतां बभूवथुः वावृतां बभूव उत्तमपुरुषे वावृतां बभूव वावृतां बभूविव वावृतां बभूविम। असः अनुप्रयोगे वावृतामासा वावृतामासतुः वावृतामासुः वावृतामासिथ वावृतामासथुः वावृतामासा उत्तमपुरुषे वावृतामासा वावृतामासिव वावृतामासिम इति इमानि रूपाणि भवन्ति। ततः अग्रे लकारः भवति लुट् लकारः। तत्र कथं रूपाणि वावर्तिता वावर्तितारो वावर्तितारः वावर्तितास्ये वावर्तितासाथे वावर्तितात्वे वावर्तिताहे वावर्तितास्वहे वावर्तितास्महे। लृट् लकारे वावर्तिष्यते वावर्तिष्येते वावर्तिष्यन्ते वावर्तिष्यसे वावर्तिष्येथे वावर्तिष्यध्वे वावर्तिष्ये वावर्तिष्यावहे वावर्तिष्यामहे। लोटि वावृत्यतां वावृत्येतां वावृत्यन्तां वावृत्यस्व वावृत्येतां वावृत्यध्वं वावृत्यै वावृत्यावहै वावृत्यामहै। लङि अवावृत्यता अवावृत्येताम् अवावृत्यन्त अवावृत्यथाः अवावृत्येताम् अवावृत्यध्वम् अवावृत्ये अवावृत्यावहि अवावृत्यामहि। विधिलिङि वावृत्येता वावृत्येयातां वावृत्येरन् वावृत्येथाः वावृत्येयाथां वावृत्येध्वं वावृत्येया वावृत्येवहि वावृत्येमहि। आशीर्लिङि वावर्तिशीष्ट वावर्तिशीयास्तां वावर्तिशीरन् वावर्तिशीष्ठाः वावर्तिशीयास्तां वावर्तिशीध्वं वावर्तिशीय वावर्तिशीवहि वावर्तिशीमहि। लुङि अवावर्तिष्ठ अवावर्तिषाताम् अवावर्तिषत अवावर्तिष्ठाः अवावर्तिषाथाम् अवावर्तिष्ठम् अवावर्तिषि अवावर्तिष्वहि अवावर्तिष्महि। लृङि अवावर्तिष्यत अवावर्तिष्येताम् अवावर्तिष्यन्त अवावर्तिष्यथाः अवावर्तिष्येथाम् अवावर्तिष्यध्वम् अवावर्तिष्ये अवावर्तिष्यावहि अवावर्तिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। समीचीनम्। अग्रे कथयति क्लिश उपतापे इत्यस्ति मूले धातुः। क्लिश्यते क्लेशिता इति रूपद्वयं प्रदत्तं वर्तते आत्मनेपदी एव। अतः रूपाणि वदामः। क्लिश्यते क्लिश्येते क्लिश्यन्ते क्लिश्यसे क्लिश्येथे क्लिश्यध्वे क्लिश्ये क्लिश्यावहे क्लिश्यामहे। सम्यक्। लिट् लकारे चिक्लिशे चिक्लिशाते चिक्लिशिरे एवं खलु। मध्यमपुरुषे चिक्लिशे चिक्लिशाथे चिक्लिढ्वे चिक्लिशे चिक्लिशिवहे चिक्लिशिमहे। लुटि क्लेशिता क्लेशितारौ क्लेशितारः क्लेशितासे क्लेशितासाथे क्लेशिताध्वे क्लेशिताहे क्लेशितास्वहे क्लेशितास्महे। ततः लृट् लकारः भवति क्लेशिष्यते क्लेशिष्यते क्लेशिष्येते क्लेशिष्यन्ते क्लेशिष्यसे क्लेशिष्येथे क्लेशिष्यध्वे क्लेशिष्ये क्लेशिष्यावहे क्लेशिष्यामहे। लोटि क्लिश्यतां क्लिश्येतां क्लिश्यन्तां क्लिश्यस्व क्लिश्येतां क्लिश्यध्वं क्लिश्यै क्लिश्यावहै क्लिश्यामहै। लङि अक्लिश्यत अक्लिश्येताम् अक्लिश्यन्त अक्लिश्यथाः अक्लिश्येताम् अक्लिश्यध्वम् अक्लिश्ये अक्लिश्यावहि अक्लिश्यामहि। विधिलिङि क्लिश्येत क्लिश्येयातां क्लिश्येरन् क्लिश्येथाः क्लिश्येयाथां क्लिश्येध्वं क्लिश्येया क्लिश्येवहि क्लिश्येमहि। आशीर्लिङि
क्लेशिशीष्ट क्लेशिशीयास्तां क्लेशिशीरन् क्लेशिशीष्ठाः क्लेशिशीयास्तां क्लेशिशीध्वं क्लेशिशीय क्लेशिशीवहि क्लेशिशीमहि लुङि अक्लेशिष्ट अक्लेशिषाताम् अक्लेशिषत अक्लेशिष्ठाः अक्लेशिषाथाम् अक्लेशिध्वम् अक्लेशिषि अक्लेशिष्वहि अक्लेशिष्महि लृङि अक्लेशिष्यत अक्लेशिष्येताम् अक्लेशिष्यन्त अक्लेशिष्यथाः अक्लेशिष्येथाम् अक्लेशिष्यध्वम् अक्लेशिष्ये अक्लेशिष्यावहि अक्लेशिष्यामहि इति इमानि रूपाणि एतद्धातुसम्बद्धानि भवन्ति। समीचीनम्। अग्रे धातुः वर्तते काश्रुदीप्तौ इति। काश्यते इति एकं रूपं प्रदत्तमस्ति। रूपाणि वदामः। काश्यते काश्येते काश्यन्ते अकर्मकः। गतधातुरपि अकर्मकः। काश्यसे काश्येथे काश्यध्वे काश्ये काश्यावहे काश्यामहे लिटि चकाशे चकाशाते चकाशिरे चकाशिषे चकाशाथे चकाशिध्वे चकाशे चकाशिवहे चकाशिमहे लुटि काशिता काशितारौ काशितारः काशितासे काशितासाथे काशिताध्वे काशिताहे काशितास्वहे काशितास्महे लृटि काशिष्यते काशिष्येते काशिष्यन्ते काशिष्यसे काशिष्येथे काशिष्यध्वे काशिष्ये काशिष्यावहे काशिष्यामहे लोटि काश्यतां काश्येतां काश्यन्तां काश्यस्व काश्येतां काश्यध्वं काश्यै काश्यावहि काश्यामहि लङि अकाश्यत अकाश्येताम् अकाश्यन्त अकाश्यथाः अकाश्येताम् अकाश्यध्वम् अकाश्ये अकाश्यावहि अकाश्यामहि विधिलिङि काश्येत काश्येयातां काश्येरन् काश्येथाः काश्येयाथां काश्येध्वम् काश्येय काश्येवहि काश्येमहि आशीर्लिङि काशिशीष्ट काशिशीयास्तां काशिशीरन् काशिशीष्ठाः काशिशीयास्तां काशिशीध्वम् काशिशीय काशिशीवहि काशिशीमहि लुङि अकाशिष्ट अकाशिषाताम् अकाशिषत अकाशिष्ठाः अकाशिषाथाम् अकाशिध्वम् अकाशिषि अकाशिष्वहि अकाशिष्महि लृङि अकाशिष्यत अकाशिष्येताम् अकाशिष्यन्त अकाशिष्यथाः अकाशिष्येताम् अकाशिष्यध्वम् अकाशिष्ये अकाशिष्यावहि अकाशिष्यामहि इति अस्य धातोः रूपाणि भवन्ति। इदानीम् अग्रिमं धातुं पश्यामः। वाश्रुशब्दे अकर्मकः अयमपि शब्दार्थकः। अस्य रूपाणि पश्यामः। वाश्यते इति उच्यते मूले, अपि च ववाशे इति लिटः अपि उच्यते। तर्हि कथं रूपाणि? वाश्यते वाश्येते वाश्यन्ते वाश्यसे वाश्येथे वाश्यध्वे वाश्ये वाश्यावहे वाश्यामहे लिटि ववाशे ववाशाते ववाशिरे ववाशिषे ववाशाथे ववाशिध्वे ववाशे ववाशिवहे ववाशिमहे लुटि वाशिता वाशितारौ वाशितारः वाशितासे वाशितासाथे वाशिताध्वे वाशिताहे वाशितास्वहे वाशितास्महे लुटि वाशिष्यते वाशिष्येते वाशिष्यन्ते लृटि लृट्लकारे एवं वाशिष्यसे वाशिष्येथे वाशिष्यध्वे वाशिष्ये वाशिष्यावहे वाशिष्यामहे लोटि वाश्यतां वाश्येतां वाश्यन्तां वाश्यस्व वाश्येतां वाश्यध्वं वाश्यै वाश्यावहि वाश्यामहि लङि वाश्येत वाश्येयातां वाश्येरन् वाश्येथाः वाश्येयाथां वाश्येध्वं वाश्येय वाश्येवहि वाश्येमहि आशीर्लिङि वाशिशीष्ट वाशिशीयास्तां वाशिशीरन् वाशिशीष्ठाः वाशिशीयास्थां वाशिशीध्वं वाशिशीय वाशिशीवहि वाशिष्यीमहि लुङि अवाशिष्ट अवाशिषाताम् अवाशिषत अवाशिष्ठाः अवाशिषाथाम् अवाशिध्वम् अवाशिषि अवाशिष्वहि अवाशिष्महि लृङ्लकारे अवाशिष्यत अवाशिष्येताम् अवाशिष्यन्त
अवाशिष्यथाः अवाशिष्येथाम् अवाशिष्यध्वम् अवाशिष्ये अवाशिष्यावहि अवाशिष्यामहि इति इमानि रूपाणि भवन्ति। सम्यक् ततः अग्रे अग्रिमः धातुः नाम स्वरितेतः नाम उभयपदिनः केचन धातवः पठ्यन्ते तान् धातून् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहृदिवन्तौष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च दिवादिप्रकरणस्यास्य अस्माकं क्रमे एषः चतुर्थः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। दिवादिप्रकरणस्य क्षन्तव्यः।